वायुपुराणम् उत्तरार्धम् द्वाविंशोऽध्यायः श्राद्धकल्पे वरुणवंशवर्णनम् ऋषय ऊचुः ऋषयश्चैव मुक्तास्तु परं हर्षमुपागताः परं शुश्रोषवो भूयः पप्रच्युस्तदनन्तरम् वंशानामानो पूर्व्येण प्राज्ञां चामित तेजसाम् स्थितिं चैषां प्रभावं च ब्रूहिण परे पृच्छताम् एवमुक्तस्ततस्तुतस्तथा सोल्लोमहर्षणः शुश्रूषामुत्तराख्याने ऋषीणां वाक्यकोविदः आख्यानकुशलो भूयः परं वाक्यमुवाचः ब्रुवतो मे निबोधस्व ऋषिराह यथा मम वंशानामानु पूर्व्येण राज्ञां चामित तेजसां स्थितिं चैषां प्रभावं च ब्रुवतो मे निबेधत वरुणस्य पत्ने समुद्रे शृणो देवेद्युदाहृता तस्या पुत्रौ कलेर्वैद्यः सुता च सुरसुन्दरी कले पुत्रौ महावीर्यो जयश्च विजयश्च वैद्यपुत्रौ घृणिश्चैव मुनिश्चैव महाबलौ प्रजानामत्तु कामानाम् अन्योन्यस्य प्रभक्षिणौ भक्षयित्वा तावन्योन्यं विनाशं समवापतुः कलेश्वरायां संजज्ञे तस्य पुत्रो मदस्मृतः त्वाष्ट्रीहिंसा कलेर्भार्या ज्येष्ठाया निकृति स्मृता असुतान्यान् कले पुत्रांश्चतुरपुरुषादकान् नाकं विघ्नं च विख्यातं सद्रमं विधमं तथा अशेरस्कस्तयोर्विघ्नो नाकश्चैव शरीरवान् सद्रमश्चैकहस्तोऽभूत् विदमश्चैकपास्मृतः सद्रमस्य तथा पत्नी तामसी पूतना स्मृता रेवती विदमस्यापि तयो पुत्रा सहस्रशः नाकस्य शकुनि पत्नी विघ्नस्य च अयोमुखी राक्षसास्तु महाशीर्षाः सन्ध्याद्वय विचारिणः रेवती पूतना पुत्रा नैरृता नामत स्मृताः ग्रहास्ते राक्षसा सर्वे बालानान्तु विशेषतः स्कन्दस्तेषामधिपतेर्ब्रह्मनोऽनुमते प्रभुः बृहस्पतेर्या भगिनी वरस्त्री ब्रह्मचारिणी योगसिद्धा जगत्कृष्णम् असक्ता चरते सदा प्रभासस्य तु सा भार्या वसुनामष्टमस्य तु विश्वकर्मा सुतस्तस्या जातशिल्पि प्रजापतिः त्वष्टा विराजो रूपाणां धर्मपौत्र उदारधीः
कर्ता शिल्प सहस्राणां त्रिदशानां च वास्तुकृत् यः सर्वेषां विमानानि देवतानां च कारः मानुषाश्चोपजीवन्ति यस्य शिल्पं महात्मनः प्रह्लादी विश्रुता तस्य त्वष्टुपत्नी विरोचना विरोचनस्य भगिनी माता त्रिशिरसस्तु सा देवाचार्यस्य महतो विश्वकर्मस्य धीमतः विश्वकर्मात्मजश्चैव विश्वकर्ममय स्मृतः सुरेणोरिते विख्याता स्वशास्तस्य यवीयसी त्वष्ट्री सा सवेतुर्भार्या पुनः सञ्जेति विश्रुता असोत तपसा सातो मनं ज्येष्ठं विवस्वतः यमो पुनरसोतासो यमञ्च यमोनाञ्चः सा तु गत्वा कुरुन् देवी वडवारूपधारिणी सवेतुश्चाश्वरूपस्य नासिकाभ्यां तु तौ स्मृतौ असोत सा महाभागा त्वन्तरिक्षेष्विनौ किल नासत्यं चैव दस्रं च मार्तण्डस्यात्मजावुभौ ऋषयौचुः कस्मान्मार्तण्ड इत्येष विवस्वानुच्यते बुधैः किमर्थं साश्वरूपा वै नासिकाभ्यामसूयत एतद्वेदितुमिच्छामस्तत्त्वं विब्रोहि पृच्छताम् श्रुत उवाच चिरोत्पन्नमतिर्भिन्नं मण्डं त्वष्ट्रा विदारितम् दृष्ट्वा गर्भवदाद्भीतः कश्यपो दुःशितोऽभवत् अण्डे द्विधा कृते त्वण्डं दृष्ट्वा त्वष्टारमब्रवीत् नैतदण्डं भवान् नूनं मार्तण्डस्त्वं भवानघ न कल्वयं मृतोऽण्डे च इति स्नेहात् पिता ब्रवीत् तस्य तद्वचनं श्रुत्वा नामान्वर्तमुदाहरत् यन्मार्तण्डो भवेद्युक्तः पित्राण्डे वै द्विधा कृते तस्मात् विवस्वान्मार्तण्डः पुराणज्ञैर्विभाष्यते ततः प्रजा प्रवक्ष्यामि मार्तण्डस्य विवस्वतः विजज्ञे सवेतुसंज्ञा भार्या यान्तु त्रयं पुरा मनोर्यवीयान् सावर्णिः संज्ञायाञ्च तथाश्विनौ शनैश्चरश्च सप्तैते मार्तण्डस्यात्मजा स्मृताः विवस्वान् कश्यपाजज्ञे दाक्षायण्यां महायशाः तस्य भार्या भवत्वाष्ट्री महादेवी विवस्वतः सुरेणोरिति विख्याता पुनः सञ्जेति विश्रुता सा तु भार्या भगवतो मार्तण्डस्याति तेजसः नातुष्यद्भर्तृरूपेण रूपयौवनशालिनी आदित्यस्य हि तद्रूपं मार्तण्डस्य हि तेजसा गोत्रेषु प्रतिरुद्धं वै नास्ति कान्तमिवाभवत्
नक्कलवयं मृतो ह्यण्डे इति स्नेहात्तमब्रवीत् अज्ञानकश्यपस्नेहान् मार्तण्ड इति चोच्यते तेजस्त्वभ्यधिकं तस्य नित्यमेव विवस्वतः येनापि तापयामास त्रीन् लोकान् कश्यपात्मजः त्रीण्यपत्याणि संज्ञायां जनयामास भैरविः द्वौ सुतौ तु महावीर्यौ कन्यां कालिन्दीमेव च मनोर्विवस्वतो ज्येष्ठः श्राद्धदेव प्रजापतिः ततो यमो यमी चैव यमजो सम्भभूवतुः शान्तवर्णन्तु तद्रूपं दृष्ट्वा संज्ञा विवस्वतः असहन्ति स्वकां जायां स्वर्णां निर्ममे पुनः महीमयि तु सा नारी तस्याच्छाया समुद्गता प्राञ्जलि प्रयता भूत्वा पुनसंज्ञाम भाषत वदस्व किं मया कार्यं सा संज्ञातामथा ब्रवीत् अहं यास्यामि भद्रन्ते स्वमेव भवनं पितुः त्वयेह भवने मह्यं वस्तव्यं निर्विशङ्कया इमौ च बालकौ मह्यं कन्या च वरवर्णिनी भर्त्रे वै नैवमख्येयं जिदं भगवते त्वया एवमुक्ता ब्रवीत् संज्ञां संज्ञाया पार्थिवीतुसाम् आकाशग्रहणाद्देवी आशयं नैव कर्हि चेत् आख्यास्यामि मतं तुभ्यं गच्छ देवे स्वमालयम् समाधाय च तां संज्ञा तथेत्युक्ता तया च सा त्वष्टो समीपमगमात् व्रीडितेव तपस्विनी पिता तामागतां दृष्ट्वा क्रुद्ध संज्ञामताब्रवीत् भर्तुस्समीपं गच्छ त्वं माजुगुप्स दिवाकरम् सैव मुक्ता तदा पित्रा नियुक्ता च पुनः पुनः वर्षाणां तु सहस्रं वै वसति स्म पितुर्गृहे भर्तुस्समीपं गच्छ त्वं नियुक्ता च पुनः पुनः आगमद्वडवा भूत्वा चाद्यरूपमणिन्दिता उत्तरान् सा कुरोन् गत्वा तृणान् यत चचारसा द्वितीयायां तु संज्ञायां संज्ञेयमिति चिन्त्यताम् आदित्यो जनयामास पुत्रावादित्यवर्चसौ पूर्वजस्य मनोस्तुल्यो सादृश्येन तु तौ प्रभु श्रुतश्रवं तु धर्मज्ञं श्रुतकर्माणमेव च श्रुतश्रवा मनुष्योऽपि सावर्णैर्वैभविष्यति श्रुतकर्मा तु विज्ञेयो ग्रहो वैयशनैश्चरः मनोरेवा भवत्स वै सावर्ण्य इति बुध्यते संज्ञा तु पार्थिवी सा वै स्वस्य पुत्रस्य वै तदा चकाराभ्यधिकं स्नेहं न तथा पूर्वजेषु वै मनुस्तच्चाक्षमत्सर्वं यमस्तद्वै न चक्षमात्
बहुशोयस्य मानस्तु सापत्न्यादते दुःखितः तां वै रोषाच्च बाल्याच्च भविनोर्तस्य वै बलात् तदा संतर्जयामास संज्ञां चैव स्वतो यमः साशशाव तत क्रोधात् सवर्णाजननियमम् पदा तर्जयसे यस्मात् पितृभार्यां यशस्विनीम् तस्मात् तवैष चरणः पतिष्यति न संशयः यमस्तु तेन शापेन भृशं पीडितमानसः मनुना सह धर्मात्मा पितुः सर्वं न्यवेदयत् भृशं शाप भयोद्विग्नः संज्ञावाक्यैर्विनिर्जितः बाल्याद्वा यदि वा मोहान् मां भवां स्त्रातुमर्हति शप्तोऽहमस्मिल्लोकेश जनन्या तपताम्बर तव प्रसादो न स्त्रातुं हेतस्मान्महतो भयात् विवस्वानेव मुक्तस्तु यमं प्रोवाच वै प्रभुः असंशयं पुत्रमहद्भविष्यं तत्र कारणम् येन त्वामावेशत् क्रोधो धर्मज्ञं सत्यवादिनम् न शक्यमेतन्मित्यातो कर्तुं मातुर्वचस्तव क्रमयो मां समादाय यास्यन्ते तु महीं तव ततपादं महाप्राज्ञ पुनः सम्प्राप्स्यसे सुखम् कृतमेवं वचः सत्यं मातुस्तव भविष्यति शापस्य परिहारेण त्वं च त्राता भविष्यसि आदित्यस्त्वब्रवीत् संज्ञां किमर्थं तनयेषु वै तुल्येष्वत्यधिकस्नेह एकस्मिन् क्रियते त्वया सा तत्परिहरन्ति वै न च चक्षे विवस्वतः आत्मना स समाधाय योगं तत्यमपश्यत तां शप्त कामो भगवान् नाशाय कुपित प्रभुः सा तत्सर्वं यथा तत्त्वम् आचचक्षे विवस्वतः विवस्वानत तच्छ्रुत्वा क्रुद्धस्त्वष्टारमध्ययात् त्वष्टा तु तं यथा न्यायम् अर्चयित्वा विभावसुम् निर्दग्धुकामं रोषेण सान्त्वयामास वैषणैः त्वातितेजसा युक्तम् इदं रूपं न शोभते असहन्ति तु तत्संज्ञा वने चरति शाद्वले द्रक्ष्यते तां भवान्द्यस्वां भार्यां शुभचारिणीम् श्लाघ्यां यौवनसम्पन्नां योगमास्ताय गोपते अनुकूलं भवेदेवं यदि स्यात् समयो मतः रूपं विवर्तयेदन्ते आद्यं श्रेष्ठमरिन्दम रूपं विवस्वतस्वासे तिर्यभूर्ध्वमधस्तता तेनासौ व्रीडितो देवो रूपेण तु दिवस्पतिः
तस्मात्त्वष्टा स चक्रं तो बहुमेने महातपाः अनुज्ञातस्ततस्त्वष्टा रूपनिर्वर्तनायतो ततोऽभ्युपगमात्त्वष्टा मार्तण्डस्य विवस्वतः भ्रमीमारोप्य तत्तेजः शातयामास तस्य वै तत्तु निर्भासितं तेजस्तेजसा प्रहृतेन तु कान्तात्कान्तत्तरं द्रष्टुम् अशुभं शुशुभे ततः ददर्शयोगमस्थाय स्वाम्भार्यां बडवां तथा अदृश्यां सर्वभूतानां तेजसा नियमेन च अश्वरूपेण मार्तण्डस्तां मुखे समभावयत् मैथुनाय विचेष्टन्ते परपुंसोपशङ्कया सा तन्निरधमच्छुक्रं नासिकाभ्यां विवस्वतः देवो तस्मादजायेतामश्विनौ विषजाम्बरो न सत्यश्चैव दस्रश्च स्मृतौ द्वावश्विनाविति मार्तण्डस्य सुतावेतावष्टमस्य प्रजापतेः कान्तरूपेण कान्तेन दर्शयामास भास्करः सा तं दृष्ट्वा तदा भार्या तुतोष च मुमोह च यमस्तु तेन शापेन भृशं पीडितमानसः धर्मेण रञ्जयामास धर्मराजस्ततस्तु सः सोलभत्कर्मणा तेन शुभेन परमद्युतिः पितॄणामाधिपत्यं च लोकपालत्वमेव च मनुप्रजापतिश्चैव सावर्णी स महायशाः भाव्यसो नागते तस्मिन् मनुसावर्णी केन्तरे मेरुपृष्टे सुरम्ये वै सद्यापि चरते प्रभुः भ्राता शनैश्चरस्तत्र ग्रहत्वं स तु लब्धवान् त्वष्टाणो तेन रूपेण विष्णोश्चक्रम कल्पयत् महाप्रतिहतं युद्धे दानव प्रतिवारणे यवीयसे तयोर्यातो यमुना च यशस्विनी अभवत्ता सरिश्रेष्ठा यमुना लोकभाविनी यस्तु ज्येष्ठो महातेजाः सर्गो यस्य तु साम्प्रतम् विस्तरं तस्य वक्ष्यामि मनोर्वैवस्व तस्य इदं तु जन्मदेवानां शृणुयाद्वा पठेतवा वैवस्वतस्य पुत्राणां सप्तानां तु महोजसाम् आपदं प्राप्य मुच्येत प्राप्नुयाच्च महद्यशः इति श्रीमहापुराणे वायुप्रोक्ते श्राद्धकल्पे वरुणवंशवर्णनं नाम द्वाविंशोऽध्यायः।